ॐ ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। प्राणान्नमो भगवते पुरुषाय तुभ्यम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda only still. Another 2022 sargas we'll need to finish. We are going at a slow pace. We'll try to finish at least 2 sargas today with borrowing time here and there. We'll dive into it. 55th sarga to start. Volunteers, please raise your hands. By the time I'll call Balama first to do it. Let us start at the Panchashah Sargah. ततस्तानाकुलान् दृष्ट्वा ततत्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् विश्वामित्रमोहितान् वसिष्ठश्चोदयामास वसिष्ठसोदयामास कामधुक्सृजयो गतः। कामधुक्सृजायो गताम्. I'll read again. Yes. ततस्तानाकुलान् दृष्ट्वा विश्वामित्रस्तोत्रमोहितान् वसिष्ठयोषधमासाय कामधुक्सृजयो गताः. Vishwamitrastra Astra. Seeing the warriors, मित्रामिस्तत्र Vishwamitrastra. विश्वामित्रात्र Seeing the warriors, विश्वामित्रास्त्रमोहितान् वसिष्ठ चोदमया मासा सोदयामासा कामधुक्सृजायो गतः. seeing the warriors created by Shabala. So we remember the story, huh? That fight is happening up. So many classes are happening. Sometimes no Mahabharata story will come into Ramayana and Rama. Today Mahabharata's class we remembered Ramayana so much. Seeing the warriors created by Shabala stupefied by the missiles of Vishwamitra and fleeing from the battlefield helter-skelter, Vasishtha commanded Shabala as follows: Evolve more and more warriors, O Vishilding cow, by dint of your yogic power of concentration. ततस्ताराकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् वसिष्ठश्चोदयामास कामधुक्सृजयो गतः। तस्याहुङ्कारतो जाताः तस्य हुम्बारवोत्सृष्ट्वा दृष्ट्वा you don't have jata? no तम्ब तस्य वोत्सृष्ट्वा संभार वोत्सृष्ट्वा
Okay. कुम्भार Kamboja. Do you have Kamboja Ravi Sannibhaha? काम्बोज रवि सन्निभ Huh. Kamboja Ravi Sannibhaha. काम्बोराज रवि सन्निभ उधसश्चाथ सम्भूताः उदस् ऊधसश्चाथ सम्भूताः ऊतसस्वत सम्भूताः बर्बरा शस्त्रपाणयः। बर्बरशस्त्रपाणयः तस्य हुम्बारवो सृष्ट्वा कम्बोजरविसन्निभाः ऊतस्तस्वदा सम्भूता बर्बरशस्त्रपाणया From her पाणयाः robe, from her rose sprang up the Kambojas, brilliant as the sun. And again from her udders were produced the Barbaras, carrying weapons in their hands. Tasya hunkarato jataha Kambojaravisannibaha Udhasaschath sambhutaha Barbara shastrapanayah Yonideshaच्च yavanaha. योनिदेशाश्च यावनः 55th sarga is going, number 55. थर्ड वन शक्रुद्देशाच्छका स्मृताः सकृते च स्वदाः शास्वदा रोमकू रोमकूपेषु म्लेच्छाश्च रोमकूपेषु च स्म्रेच रोमकूपेषु म्लेच्छाश्च रोमकूपेषु च स्लो संलोच म्लेच्छ ओ संलोच कारिताः सकिरातकाः हारिता सखी हारिता सखिरादः योगिनिदेशाश्च यावनः सकृदेशास् कास्तता रोमकूपेषु संलोच हारिता सखिरा राधः किरातकाः from her राधकाः from her सखिराधकाः From her genitals came forth the Yavanas, while those that issued from her anus were known as the Shakas. From the pores of her skin originated the Mlechas and the Haritas along with the Kiratas. Yonideshacha Yavanaha Shakruddeshacha Smritaha Romakupeshu Mlechascha Haritasa Kiratakaha Taistannishoditam Sarvam. यस्सन्निशितं सैन्यं सर्वं सैन्यं ओके विश्वामित्रस्य तत्क्षणात् विश्वामित्रस्य दक्षिणात् सपदाति गजं साश्वम् सपतति स गजं साश्वम् सरथं रघुनन्दन सरतं रघुनन्दन यस्य यस्य यस्तन्निशितं सैन्यं विश्वामित्रस्य दक्षिणात् सपाताति गजं साश्वं सरतं रघुनन्दन by them was wiped out instantly the entire army of Vishwamitra, including the foot soldiers and elephants, horses and chariots. O scion of Raghu. तैस्तन्निषूदितं सर्वं विश्वामित्रस्य तत्क्षणात् सपदाति गजं साश्वं सरथं रघुनन्दन. You remember he had that one Akshavini, Vishwamitra, and Vasishtha had nothing. So now that's why in that same order, soldiers, elephant, horses, chariots, whatever we saw as Akshavini, everything is destroyed. Of whose? Of Vishwamitra. By whom? By this Kamadu. And she has generated. Vishwamitra, Vasishtha doesn't have any Senya. दृष्ट्वा निषूदितं सैन्यम् दृष्ट्वा निषूदितं सैन्यं वसिष्ठेन महात्मना वसिष्ठेन महात्मना विश्वामित्रसुतानां तु विश्वामित्रसुतानां तु शतं नानाविधायुधम् सदं नानाविधायुधं दृष्ट्वा अभ्यथा one more नानाविधायुधम् अभ्यधावत्सु संक्रुद्धम् विश्वामित्रसुतां तु सदं नानाविधायुधम् okay read दृष्ट्वा read निशूषितं सैन्यं वसिष्ठेन महात्मना
विश्वामित्रसुतानां तु सदं नानाविधायुधम् नेक्स्ट वन अभ्यधावत्सु संक्रुद्धम् अप्यादवात् सुधा संकृतम् वसिष्ठं जपतां वरम् वसिष्ठं जपतां वरम् हुङ्कारेणैव तान् सर्वान् पूङ्गारेणैव तान् सर्वान् निर्ददाह महान् ऋषिः तताह भगवान् ऋषिः ओके तताह भगवान् ऋषिः ओके ओके अप्यदावात् अप्यदावात् संकृतं वसिष्ठं जपतां वरम् ृङ्गारेणैव तान् सर्वान् तताह भगवान् ऋषिः थैंक यू बालमा थैंक यू मैडम no call Varsha. Seeing the army of their father exterminated by the mighty Vasishtha, Vishwamitra's 100 sons rushed most furiously towards Vasishtha, the foremost of the ascetics, carrying weapons of various kinds. The great Rishi Vasishtha, however, reduced them all to ashes by his very roar. दृष्ट्वा निषूदितं सैन्यं वसिष्ठेन महात्मना विश्वामित्रसुतानां तु शतन्नानाविधायुधम् अभ्यधावत्सु संक्रुद्धं वसिष्ठं जपतां वरम् हुङ्कारेणैव तान् सर्वान् निर्ददाह महान् ऋषिः. Okay, so next. Litama, let's start with you. We will do 5 verses. ते साश्वरथपादाताः पादाता ते साश्वरथपादाता वसिष्ठेन महात्मना वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा विश्वामित्रसुतास्तथा दृष्ट्वा विनाशितान् सर्वान् दृष्ट्वा विनाशितान् सर्वान् बलं च सुमहायशाः बलं च सुमहायशाः सव्रीडं चिन्तयाविष्टः सव्रीडं चिन्तयाविष्टः विश्वामित्रो भवत्तदा विश्वामित्रो भवत्तदा समुद्र इव निर्वेगः समुद्र इव निर्वेगः दंष्ट्रैवोरगः भग्नद भग्नद्रंष्ट्रैवोरगः परक्त इवादित्यः उपरक्त इवादित्यः सद्यो निष्प्रभताङ्गतः सद्यो निष्प्रभताङ्गतः पुत्रबलो हतपुत्रबलो दीनः नूनपक्ष इव द्विजः नूनपक्ष इव द्विजः अथ सर्वबलोत्साहः हत सर्वबलोत्साहः निर्वेदं समपद्यत निर्वेदं समपत्यत सपुत्रमेकं राज्याय सपुत्रमेकं राज्याय पालयेति नियुज्य च बालयेति नियोज्य च दिवीं क्षत्रधर्मेण पृथिवीं क्षत्रधर्मेण वनमेवाभ्यपद्यत वनमेवाभ्यपत्यत ते साश्वरथपादाता वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा दृष्ट्वा विनाशितां सर्वान् बलं च सुमहायशाः सव्रीडन् चिन्तयाविष्टः विश्वामित्रो भवत्तदा समुद्रैव निर्वेगः भग्नद्रंष्ट्रैव इवोरगः
उपरक्त इवादित्यः सद्यो निष्प्रभताङ्गतः हत्पुत्र बलोद्दीनः लूणपक्ष इव द्विजः हत सर्वबलोत्साहः निर्वेदं समपत्यत सपुत्रमेकं राज्याय पालयेति नियुज्य च पृथिवीं क्षत्रधर्मेण वनमेवाभ्यपत्यत. Okay, Lalutama, but don't lower your hand for the next round. We would get it. The sons of Vishwamitra were reduced to ashes in an so Ashvaratha Pada Taha only. The plural should happen there. Ha. Were reduced to ashes in an instant with the horses, chariots, and foot soldiers by the mighty Vasishtha. Seeing them, all as well as his army annihilated, the exceptionally illustrious Vishwamitra was forthwith filled with anxiety mixed with shame. He resembled the ocean that has lost its fury and the snake whose fangs have been broken, and suddenly became lusterless like the eclipsed sun. Having lost his sons and army, he felt miserable like a bird whose wings have been clipped. Nay, with all his strength and spirit shattered, he reached a state of despondency. Nay, enjoying his only surviving son in the words, rule the earth according to the moral code prescribed for a Kshatriya in order to carry on the administration, he retired to the woods alone. ते साश्वरथपादाताः वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा दृष्ट्वा विनाशितान् सर्वान् बलं च सुमहायशाः सव्रीडन् चिन्तयाविष्टः विश्वामित्रोऽभवत्तदा समुद्र इव निर्वेगः अंष्ट्रैवोरगः उपरक्त इवादित्यः सप्यो निष्प्रभताङ्गतः हतपुत्रबलो दीनः लूनपक्ष इव द्विजः हतः सर्वबलोत्साहः निर्वेदं समपद्यत सपुत्रमेकं राज्याय पालयेति नियुज्य च पृथिवीं क्षत्रधर्मेण वनमेवाभ्यपद्यत. Nikhilaji, next 5. सगत्वा हिमवत्पार्श्वे सगत्वा हिमवत्पार्श्वे किन्नरोरगसेवितम् किन्नरोरगसेवितम् महादेवप्रसादार्थम् तपस्तेपे महातपाः तपस्तेपे महातपाः केनचित्त्वथ कालेन केनचित्त्वथ कालेन देवेशो वृषभध्वजः देवेशो वृषभध्वजः दर्शयामास वरदः दर्शयामास वरदः विश्वामित्रं महामुनिम् विश्वामित्रं महामुनिम् किमर्थं तप्यसे राजन् किमर्थं तप्यसे राजन् ब्रूहि यत्ते विवक्षितम् ब्रूहि यत्ते विवक्षितम् वरदोऽस्मि वरो यस्ते वरदोऽस्मि वरो यस्ते काङ्क्षितः सोऽभिधीयता काङ्क्षितः सोऽभिधीयताम् एवमुक्तस्तु देवेन एवमुक्तस्तु देवेन विश्वामित्रो महातपाः विश्वामित्रो महातपाः प्रणिपत्य महादेवम् प्रणिपत्य महादेवम् विश्वामित्रो ब्रवीदिदम् विश्वामित्रो ब्रवीदिदम् यदि तुष्टो महादेव यदि तुष्टो महादेव वेदो ममानघ धनुर्वेदो ममानघ साङ्गोपाङ्गोपनिषदः
सङ्गोपाङ्गोपनिषदः तरहस्यः प्रदीयताम् तरहस्य प्रदीयताम् स गत्वा हिमवत्पार्श्वे किन्नरो रगसेवितं महादेवप्रसादार्थं तपस्तेपे महातपाः केनचित्त्वथ कालेन देवेशो वृषभध्वजः दर्शयामास वरदः विश्वामित्रं महामुनिं किमर्थं तप्यसे राजन् ब्रूहि यत्ते विवक्षितं वरदोऽस्मि वरो यस्ते काङ्क्षितः सोऽभिधीयताम् एवमुक्तस्तु देवेन विश्वामित्रो महातपाः प्रणिपत्य महादेवं विश्वामित्रो ब्रवीदिदं यदि तुष्टो महादेव धनुर्वेदो ममानघ सङ्गोपाङ्गोपनिषदः तरहस्य प्रदीयताम् Good. Thank you. Repairing to a slope of the Himalayas, resorted to by Kinnaras and Nagas, Vishwamitra, who had now turned a great ascetic, practiced austerities for the pleasure of Lord Shiva, the supreme deity. Sometime later, Lord Shiva, whose ensign bears the emblem of a bull, the paramount ruler of gods and the bestower of boons, actually revealed himself before the great sage Vishwamitra and said, "Wherefore do you practice austerities, O king? Speak out what is there in your mind. I am the bestower of boons. The boon which is sought by you may be made known to me." When the great ascetic Vishwamitra was told thus by the Lord, the former replied to him as follows, falling prostrate before him. "If you are pleased with me, O supreme deity, the science of archery with its inmost secrets, including the branches of knowledge directly or distantly auxiliary to it, as also the sacred texts forming part of it, may kindly be revealed to me, O sinless one." स गत्वा हिमवत्पार्श्वे किन्नरोरगसेवितं महादेवप्रसादार्थं तपस्तेपे महातपाः केनचित्त्वथ कालेन देवेशो वृषभध्वजः दर्शयामास वरदः विश्वामित्रं महामुनिं किमर्थं तप्यसे राजन् ब्रूहि यत्ते विवक्षितं वरदोऽस्मि वरो यस्ते काङ्क्षितः सोऽभिधीयताम् एवमुक्तस्तु देवेन विश्वामित्रो महातपाः प्रणिपत्य महादेवं विश्वामित्रो ब्रवीदिदं यदि तुष्टो महादेव धनुर्वेदो ममानघ साङ्गोपाङ्गोपनिषदः सरहस्यः प्रदीयताम्. Rajiv ji, for next 6. यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षसु प्रतिभान्तु ममानघ तव प्रसादाद्भवतु देवदेव ममेप्सितम् एवमस्त्विति देवेशः वाक्यमुक्त्वा गतस्तदा